पार्श्वे नक्षत्राणि रूपम् अस्मिन्नव्यात्तम् विष्टम् मनिषाणाम् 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 ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवाक्षरं परमं प्रभुं विश्वरः परमं नित्यं विश्वं नारायण गो हरि विश्वमेवेदं पुरुषः सद्विश्वमुपजीवति हरिं विश्वस्यात्मेश्वरगो शाश्वतगो शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायण परं ब्रह्मरत्वं नारायणः परः नारायण परो ज्योतिरात्मा नारायणः परः यच्च किञ्चित् जगत्यस्मिन् दृश्यते श्रूयतेऽपि वा बहिश्च तत्सर्वं व्याप्य नारायण स्थिरः अनन्तमव्ययं कविगो समुद्रेन्द्रं विश्वशम्भुवं पद्मकोश प्रतीकाशको हृदयं चाप्यथो मुखम् अधो निश्चाभिरस्यान्दुहाभ्यामुपरि तिष्ठति हृदयं तद्विजानीयाद्विश्वस्यायतनं महत् सन्दधगो शिराभिस्तुलं वत्याकोश सन्निभं तस्यान्ते सुशिवगो सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः ग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः तापयति स्वन्देहमापादतलमस्तकं तस्य मध्ये वह्निशिखाणीयोद्भाव्यवस्थितः मध्यस्थाविद्युल्लेखे अभास्वराशोकमत्तन्वीपीताभास्यात्तनूपमास्याशिखाया मध्ये परमात्माव्यवस्थितः ब्रह्मासेन्द्रसोऽक्षरः परमस्वरात्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वे तं विरूपाक्षं विश्वरूपाय वै नमः नारायणाय विद्महे वासुदेवाय धीमहि नो विष्णुः प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि नो विष्णुः प्रचोदयात् विष्णोर्ध्वगं वीर्यानि प्रवोचय्यः पार्थिवानि विभवे जागो धियोऽस्कभाजदुत्तरगो सधस्थं विचक्रमाणस्त्रेधोनुगायो विष्णो धराटमसि विष्णो पृष्ठमसि विष्णोश्चत्रे स्थो विष्णोऽस्योरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वास्य प्रियमभिपातो अस्य यन्त्रे वयवो मदन्ति क्रमस्य सहिवं धुरित्था परे परमे मथ उत्सह विष्णुस्तव ते वीर्याय कुचरोषु त्रिषु विक्रमणेषु क्षीयन्ति भुवनादि विश्वा मात्रया तनुवावृधानाश्नुवन्ते विद्मलदसि पृथिव्या विष्णो देवत्वमस्य विश्वेक्रमे पृथिवीमेष एता विष्णुर्मनुषेदस्यन्दो अस्य कीलयोजना सह क्षिजिगो सुजनिमाजकार देवः पृथिवीमेष एताक्रमे विष्णुरस्तु तवसस्तवीयाश्यस्य स्थविरस्य नामा देवामङ्गुरायतो विष्णुर्विजक्रमे विष्णुर्विजक्रमे त्रेधानि दधे पदं समूढवस्य भागं सुरे पदा विचक्रमे विष्णुर्गोपादाभ्यः धर्माणि धारयन् कर्माणि पश्यत यतो व्रतानि पस्पशेन्द्रस्य युज्यः सखा विष्णोः परमं पदगो सदा पश्यन्ति सूरयः क्षुरातम् तन्त्रिप्रासोऽपि पन्यवो जागृवागो सः समिन्धते यत्परमम् पदम् हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः महावः जातवेदो लक्ष्मीमनपगामिनी हिरण्यम्
बिन्दे जंगामस्वं पुरुधानाम अश्मपूर्वाम रथमध्याम हस्तिनाम प्रबोधिनी श्रियं देवेमुपत्पये श्रीर्मादेवेर्जुषता रामसोऽस्मिताम् हिरण्यप्राणारामार्द्रान्वरन्तीम् तृप्तान् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णान्ताविहोपत्पये श्रियं चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियं लोके देवजुष्ट यथोदय च भव्यम् उदावृतत्तस्येषावः यदन्नेनादिरोहति एतावानस्य महिमा अतो ज्यायागश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादम् जय सर्वमेव देवा प्रोति सर्वं जयति हरिः ओम विलायाड पडदयम कोंड गड्डनाय போறேன் சென்னையல இந்த குணங்கம் விளையாட பொழுது எம் கொண்டு